हरिः ॐ सोमव्रते तव मनस्तनूखु विभ्रताः प्रजावन्ताः सचेमहि एकते रुद्रभागाः सहस्राम्बिकयातन् जुखस्वस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमदिमज्जवदेवन्त्र्यम्बकम् यथा नो वस्य संस्कर्द्यथा नः श्रेयसंस्कर्द्यथा नो व्यवसाययात भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं सुखं मेख्याय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुतः एतत्ते रुद्रा वसन्तेन परो मुजवतोतिः अवततधन्वापि नाकावसः कृत्तिवासा अयज्ञसन्नः शिवोतिः त्र्यायुखं जमदग्नेः कश्यपस्य त्र्यायुखम् यद्देवे खुत्र्यायुखं तन्नो अस्तु त्र्यायुखं शिवो नामा शिश्वदितिस्ते पिता नमस्ते अस्तु मामा हिग्मुषिः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखा यसु प्रजास्त्वाय सुवीर्याय ॐ